महोदय। अस्तु अस्तु तर्हि वयम् अग्रे चलामः। गणेशवन्दनां कृत्वा आरम्भं कुर्मः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गतदिवसे वयं बहुवचनस्य उच्चारणं कृतवन्तः न, पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च। तर्हि ततः वयम् अग्रे चलामः। इतोपि तत्र एकवारं पश्यन्तु, यदि पुल्लिङ्गे भवति सः देवाः इति पठितवन्तः, बहुवचने ते देवाः, सः देवः ते देवाः, के देवाः एकवारं शीघ्रं शीघ्रम् अहं समापयामि। सः देवः ते देवाः, के देवाः ते देवाः, हे देवाः, एषः व्याघ्रः एते व्याघ्राः, के व्याघ्राः एते व्याघ्राः, एते व्याघ्राः। पुनः वदतु। एते व्याघ्राः, एते व्याघ्राः। सा माला, का माला सा माला, ताः मालाः, काः मालाः ताः मालाः। एषा द्विचक्रिका एताः द्विचक्रिकाः, काः द्विचक्रिकाः एताः काः एताः द्विचक्रिकाः, सम्यक्। सा लेखनी ताः लेखन्यः, लेखनी लेखन्यः ताः लेखन्यः, काः लेखन्यः कृपया सर्वे मिलित्वा वदन्तु, अनन्तरं न, सब लोग मिल करके एक साथ बोलें, आगे पीछे नहीं। एषा द्रोणी एताः द्रोण्यः, काः द्रोण्यः अस्तु अग्रे आम् अस्तु अग्रे अहं नामोच्चारणं करिष्यामि, ते एव वदिष्यन्ति। तर्हि एतावत्पर्यन्तं वयं पठितवन्तः। इदानीम् अग्रे चलामः। भवान् भारतीयः, पुल्लिङ्गे भवति भवान्, यथा भवान् शिक्षकः, भवान् गायकः, भवान् नायकः, भवान् छात्रः, एवं प्रकारेण। तर्हि भवान् भारतीयः, भवन्तः भारतीयाः, बहुवचने भवन्तः, भवान् भारतीयः, भवान् भारतीयः, भवान् भारतीयः, भवन्तः भारतीयाः। भवान् इति प्रश्नः भवति। क्षम्यतां, न दृश्यते, एवं स्क्रीन् न दृश्यते। अस्तु एक निमेष। अधुना दृश्यते यदु? अस्तु। तर्हि भवान् भारतीयः, भवन्तः भारतीयः, भवान् भारतीयः, भवन्तः भारतीयाः, भवान् भक्तः, भवान् भक्तः, भवन्तः भक्ताः, भवान् भक्तः, भवन्तः भक्ताः। विनीता महोदय भवती वदतु। भवान् पुरुषः,
पुरुषाः भवन्तः पुरुषाः, न सम्यक् उच्चारणम् आकारान्तस्य। शिक्षा जी, भवान् सज्जनः। जनाः भवन्तः सज्जनाः, शोभनम्। शुभ अथिया महोदय, भवान् नागरिकः। भवन्तः नागरिकाः। भवन्तः नागरिकाः। दीपाली महोदय, भवान् देशभक्तः। भवन्तः देशभक्तः भवन्तः देशभक्तः न देशभक्ताः, भवन्तः देशभक्ताः। भवान् दृढसङ्कल्पः, गायत्री महोदय। भवन्तः दृढसङ्कल्पाः। आम्। स्त्रीलिंगे भवति भवती इति। भवती भारतीया, भवती भवत्यः, भवती भवत्यः, भवती भारतीया, भवत्यः भारतीयाः। भवती भक्ता, भवती भक्ताः भवत्यः भक्ताः। भवत्यः भक्ताः, भवती भक्ता भक्ताः न भवती भवत्यः, भक्ता भक्ताः। तर्हि भवत्यः भक्ताः। भवती महिला, भवत्याः महिलायाः। महिलायाः किमर्थं? भवत्यः महिलाः। महिलाः। विनीता महोदय, भवती सज्जना। भवत्यः सज्जनाः भवत्यः सज्जनाः, सम्यक्। गीता महोदय, भवती नागरिका। भवत्यः नागरिकाः सम्यक्। ऋषि जी, भवती देशभक्ता। ऋषिराज। भवत्यः देशभक्ताः उत्तमं, शोभनम्। शालिनी महोदय, भवती दृढसङ्कल्पा। भवत्याः शङ्कलायाः न, तत्र किम् अस्ति? भवती दृढसङ्कल्पा। तर्हि अत्र किमस्ति? भवत्यः, भवत्याः न। भवत्याः भवति चेत् षष्ठी विभक्तौ न सम्बन्धकारकं तत्र भविष्यति। भवत्यः, भवत्यः भवत्यः दृढसङ्कल्पा, दृढसङ्कल्पाः। भवत्यः दृढसङ्कल्पाः। न ज्ञातवती? अग्रे चलामः। भवती जननी, यथा भवती भवत्यः तथैव जननी जनन्यः, लेखनी लेखन्यः, अङ्कनी अङ्कन्यः, घटी घट्यः, नदी नद्यः। न तर्हि भवती जननी, भवत्यः जनन्यः, शोभनम्। अग्रे वदिष्यति राधे। राधे राधे इति नाम्ना यः अस्ति। भवती भगिनी। भवत्यः भगिन्यः। भवत्यः भगिन्यः, शोभनम्। दवे महोदय, दवे कृष्ण। भवती गृहिणी। भवन्त्याः गृहिण्या। भवन्त्याः न, भवत्यः। भवन्त्याः भवत्यः गृहिण्या। उपरि लिखितमस्ति भवत्यः। भवत्यः गृहिण्या। भवत्यः गृहिण्यः, सम्यक्। उपासना जी, भवती सखी। भवत्याः सख्या सख्यः, सखी सख्यः, भवत्यः सख्यः। भवत्याः सख्यः भवत्याः न, भवत्यः। भवत्याः नाम किं तथा भवति न, अत्र भवत्यः। भवती सखी, भवती सखी, भवती सखी, भवत्यः सख्यः। उर्वशी महोदय, भवती प्रतिवेशिनी।
भवत्या प्रतिवेशिना प्रतिवेशिन्यः प्रतिवेशिनी प्रतिवेशिन्यः प्रतिवेशिनी प्रतिवेशिनी वेशिनीयः प्रतिवेशिन्यः भवत्यः प्रतिवेशिन्यः प्रतिवेशिन्यः प्रीति महोदय भवती अधिकारिणी भवत्याः अधिकारण्याः भवत्याः कथं भविष्यति भवती तु पुरातना अस्ति न भवती भवत्यः भवत्यः अधिकारिण्यः भवती अधिकारिणी अधिकारण्याः विवेक प्रजापति महोदय भवती मृदुभाषिणी भवत्याः मृदुभाषण्यः भवत्यः मृदुभाषिण्यः सम्यक् अग्रे चलामः अहं भारतीयः यदा स्वस्य वार्ता भवति तदा किं भवति अहम् अहं भारतीयः पुल्लिङ्गे अस्ति चेत् भारतीयः स्त्रीलिङ्गे भवति तदा भारतीया कस्य ध्वनिः आगच्छति भवती अहं भारतीयः अथवा अहं भारतीया भवान् भारतीयः भवान् भारतीयः भवती भारतीया भवती भारतीया वयं भारतीयाः वयम हम सभी ना अहम भारतीया मैं भारतीय हूँ वयम भारतीयाः अहम भारतीया वयम भारतीयाः अहम भक्ता शिक्षा जी वक्ता शिक्षा में अस्तु सम्यक् हाँ शिक्षा जी अहम धीरा वयं धीराः शालिनी महोदय अहं सज्जनाः वयं सज्जनाः अहम सज्जना वयम सज्जनाः सम्यक् गायत्री महोदय अहं नागरिकायाः याः किमर्थं वयं सर्वत्र भवति नागरिकायाः याः सर्वत्र किमर्थं भवति योजयति अहं नागरिका वयं नागरिकाः नागरिकाः धन्यवादः विवेक महोदय अहम देशभक्ता अथवा भवान् देशभक्तः न अहम देशभक्तः भवान् देशभक्तः वयं देशभक्ताः सम्यक् उर्वशी महोदय अहम दृढसङ्कल्पा वयं दृढसङ्कल्पाः वयं दृढसङ्कल्पाः शोभनम् उत्तमम् अग्रे चलामः गृहमस्ति न सर्वेषां पार्श्वे गृहं भवति एव गृहे एव निवसन्ति अथवा वने तु कोऽपि न निवसति अत्र अस्तु तु तत्र वस्तूनि भवन्ति न तर्हि कति संख्यकानि वस्तूनि सन्ति तस्मिन् विषये अयं नाम संख्यात्मकः यदि भवति किमपि प्रश्नः तदा कति कितने न यथा गृहमस्ति तत्र जनाः भवन्ति एव न तर्हि अत्र पश्यन्तु 7 जनाः प्रश्नः भवति कति जनाः सन्ति तर्हि 7 जनाः सन्ति अथवा कति फलानि सन्ति 6 फलानि सन्ति कति स्थालिकाः सन्ति 8 स्थालिकाः सन्ति नाम कति इति इत्यस्य प्रश्नः सर्वदा बहुवचने भवति न यतोहि ज्ञानं नास्ति एकवचने अस्ति द्विवचने अथवा बहुवचने अवगतवन्तः कति इसके साथ जब प्रश्न होता है तो वह बहुवचन में होता है ना यथा कति जनाः सन्ति यदि एकः जनः अस्ति तथापि एवं न भविष्यति कति जनः अस्ति न यतोहि ज्ञानं नास्ति यत्
जनः अस्ति, जनौ स्तः अथवा जनाः सन्ति, अतः प्रश्नः सर्वदा बहुवचने भवति। उत्तरं यथा अस्ति, एकः जनः अस्ति, द्वौ जनौ स्तः, अथवा त्रयः जनाः सन्ति, अथवा बहवः जनाः सन्ति। अत्र यथा अस्ति, कति आसन्दाः सन्ति? वदन्तु। पंच सप्त आसन्दाः आसन्दाः सन्ति। पञ्च सप्तः सन्ति। पञ्च पञ्च आसन्दाः सन्ति। आम्। कति पुस्तकानि सन्ति? सप्त पुस्तकानि सन्ति। सप्त पुस्तकानि सन्ति। कति स्थालिकाः सन्ति? अष्टस्थालिकाः सन्ति। अस्ति स्थालिकाः सन्ति। अब अधुना भवतां गृहे किं किं कति संख्यका अस्ति न तद्वदन्तु। तर्हि सर्वप्रथमं शिक्षानायक जी, भवत्याः गृहे कति जनाः सन्ति? मम गृहे 5 जनाः सन्ति। अस्तु, सम्यक्। ऋषिराज जी, भवत्याः गृहे कति जनाः सन्ति? मम गृहे 4 जनाः सन्ति। चत्वारः जनाः सन्ति। मम गृहे 4 जनाः सन्ति। शोभनम्। गीता सोलंकी महोदय, भवत्याः गृहे अब जनानां विषये न, इतोपि अग्रे चलामि। भवत्याः गृहे कति व्यजनानि सन्ति? मम गृहे 5 व्यजनानि सन्ति। आम्, सम्यक्। प्रीति महोदय, आं महोदय। भवत्याः गृहे कति गोलदीपाः सन्ति? मम गृहे अनेकादिगोलदीपाः सन्ति। अनेकाः गोलदीपाः सन्ति। अस्तु। उपासना जी, भवत्याः गृहे कति चमसाः सन्ति? मम गृहे 10 चमसाः सन्ति। 10, केवलं 10। 10 तु बहुवचने एव अस्ति न, अतः 10 चमसाः सन्ति। अस्तु। धापूजी, भवती वदतु वाक्यम्। मम गृहे 5 उत्पीठिकाः सन्ति। 5 उत्पीठिकाः सन्ति। सम्यक्। तर्हि प्रश्नः भविष्यति, भवत्याः गृहे कति उत्पीठिकाः सन्ति? न ज्ञातवन्तः सर्वेपि? अग्रे चलामः। स्यूतः पुस्तकम्। स्यूतः पुस्तकम्। पुस्तकं स्यूते अस्ति। पुस्तकं स्यूते अस्ति। स्यूतः स्यूते। पुस्तकं कुत्र अस्ति? अस्तु। चषकः। चषकः हस्तः। हस्तः हस्ते। चषकः हस्ते अस्ति। चषकः कुत्र अस्ति? अस्तु। अग्रे अहं नाम स्वीकरोमि, ते वदिष्यन्ति। चमसः, स्थालिका। अन्यथा अत्र तु केवलम् इदानीम् अभ्यासाय एव अस्ति न। स्थालिका, स्थालिकायां। शिक्षानायक जी वदतु, चमसः कुत्र अस्ति? चमसः स्थालिकायाम् अस्ति। अत्र स्थालिका स्थालिकायां। स्त्रीलिंगे इति याम इति योजयन्तु, तथा च पुल्लिंगे यथा हस्तः हस्ते, केवलम् एकारां न। द्रोणी कूर्चः। द्रोणी द्रोण्यां। नदी नद्यां। घटी घट्यां। सूची सूच्यां। तर्हि कूर्चः द्रोण्याम् अस्ति। कूर्चः कुत्र अस्ति?
द्रोण्याम् अस्ति। कूर्चः द्रोणायाम् अस्ति। द्रोणयां न द्रोण्यां। चालनी चमसः। एक बारम भवन्तः वाक्यं वदन्ति चेत पर्याप्तम, केवल एक बार बोल दीजिए बस, उसे बार बार करने की आवश्यकता नहीं है। चमसः चालन्याम् अस्ति। चालनी अस्ति, चमसः अस्ति। चमसः चालनी मध्ये न तर्हि चालन्यां। चमसः चालन्याम् अस्ति। चमसः कुत्र अस्ति? चमसः चालन्याम् अस्ति। चमसः चालन्याम् अस्ति। आम्। यथा पुल्लिंगे भवति तथैव नपुंसकलिंगेपि वाक्यं भवति। पुस्तकं पुस्तके। पुस्तकं पुस्तके। चित्रम् अस्ति, पुस्तकम् अस्ति। चित्रं पुस्तके अस्ति। इदानीम् अभ्यासं कुर्मः न, यथा आसन्दः आसन्दे, हस्तः हस्ते हस्ते, स्यूतः स्यूते ग्रन्थः ग्रन्थे देशः दीपः दीपे दीपे। पुस्तकं पुस्तके, सम्यक्। भवनं फलकं वाहनं नगरं नहरे नास्ति, यत्र नगरम् अस्ति, यतः नगरे, नहरे न। वस्त्रं वस्त्रे। अग्रे माला मालायां। माला अत्र मन्ये अग्रे अभ्यासः नास्ति चेत् अहम् अव्यव अभ्यासम् अच्छा अस्ति अस्ति। पत्रिका पत्रिकायां न। शाखा शाखायाम्। अत्र स्त्रीलिंगे यथा लेखनी लेखन्यां, कर्तरी कर्तर्यां, घटी घट्यां, कूपी कूप्याम्, अंकनी अंकन्यां, द्रोणी द्रोण्याम्। इदानीं भवन्तः तावत् अभ्यासं कृतवन्तः, अग्रे वाक्यानाम् अभ्यासः भवेत्। पश्यन्तु। घटी हस्तः अस्ति। घटी हस्ते अस्ति। घटी कुत्र अस्ति? अब इदानीम् अहं नाम स्वीकरोमि, ते वदिष्यन्ति वाक्यम्। शिक्षानायक जी वदतु। मृगः कुत्र अस्ति? मृगः वने अस्ति। मृगः वने अस्ति, सम्यक्। दीपाली महोदय, फलं कुत्र अस्ति? फलं वृक्षे अस्ति। धापू चौधरी जी, बालकः कुत्र अस्ति? बालकः गृहे अस्ति। प्रीति महोदय, नवीनं वाक्यं वदतु भवती किमपि। अहं गृहे अस्मि। अस्तु। अथवा पुत्रः गृहे अस्ति न। शालिनी महोदय, शालिनी महोदय, महोदय
अर्चकः मन्दिरं अर्चकः मन्दिरे अस्ति अर्चकः मंदिरे अस्ति सम्यक्। ऋषिराज पुस्तकं कुत्र अस्ति? पुस्तकं ग्रन्थालये अस्ति पुस्तकं ग्रन्थालये अस्ति। तर्हि नाम किं भवतः? ऋषिराज एव न? आं महोदय कस्यां कक्षायां पठति? सप्तम कक्षायाः पठति कक्षायां न? अस्तु सम्यक्। आं महोदय छात्रः पाठशालायां अस्ति। छात्रः कुत्र अस्ति? अस्ति अग्रे वदिष्यति गीता महोदय। वार्ता कुत्र अस्ति? वार्ता पत्रिकायाम् अस्ति। अग्रे वदिष्यति शुभ अथिया महोदय। उपनेत्रं पेटिकायाम् अस्ति। सम्यक्। उपासना जी जलं कुत्र अस्ति? जलं कूप्याम् अस्ति। कूपी कूप्याम्। अस्तु महोदय। राधे राधे राधे। मषि लेखन्याम् अस्ति। मशी लेखन्याम् अस्ति सम्यक्। अर्जुन जी जी महोदय। ज्येष्ठः कुत्र अस्ति? दोबारा महाराज महोदय। ज्येष्ठः कुत्र अस्ति? ज्येष्ठः काश्याम् अस्ति। पुनः वदतु एकवारं वाक्यं। ज्येष्ठः काश्याम् अस्ति। एतत् वाक्यं शुद्धरूपेण वदिष्यति यशा महोदय। सम्यक् करोतु वाक्यं। शिक्षा जैन जी सम्यक् करोतु। ज्येष्ठः काश्याम् अस्ति ज्येष्ठः काश्याम्। अत्र ज्येष्ठयः अथवा अन्यत् किमपि ज्येष्ठयाम् अथवा ज्येष्ठे न भविष्यति। तद् प्रातिपदिकम् अस्ति, अतः तथैव ज्येष्ठः काश्याम् अस्ति। सम्यक्। पुष्पं पुष्पाधानि। अग्रे वदिष्यति विनीता महोदय। विनीता महोदय। पुष्पाधान्या अस्ति सिकंदर महोदय सम्यक् करोतु। सिकंदर सती महोदय। गुरुजी मैं अभी बाहर हूँ, मुझे यहाँ पे आवाज बहुत है इसलिए मैं नहीं बोल सकता। अस्तु। विवेक जी वाक्यं सम्यक् करोतु। पुष्पं पुष्पधान्याम् अस्ति। पुष्पाधानि पुष्पाधान्यां। पुष्पं पुष्पाधान्याम् अस्ति। विद्यालयः विद्यालये। छात्रः कुत्र अस्ति? छात्रः विद्यालये अस्ति। यः वक्तुम् इच्छति सः हस्तम् उत्थापयेत् शीघ्रं न। ये बीच में हाथ का जो निशान बना हुआ है आप उसको करिए जिसको भी बोलना हो। हाँ, गीता सोलंकी महोदय। मीनः कुत्र अस्ति? नद्याम् अस्ति। हाँ, शिक्षा जैन जी। माता गृहे अस्ति। सम्यक्। धापू चौधरी जी। बालकः क्रीडाङ्गणे अस्ति क्रीडाङ्गणं क्रीडाङ्गणे। बालकः क्रीडाङ्गणे अस्ति। प्रीति जायसवाल महोदय। मशी कुत्र अस्ति? मशी लेखन्या अस्ति। शिक्षा जैन जी। अर्चकः कुत्र अस्ति?
अर्चिका मन्दिरे अस्ति। उपासना सिद्धू जी। पुष्पं वाटिकायाम् अस्ति। पुष्पम वाटिका वाटिकायां, पुष्पम वाटिकायाम् अस्ति। अग्रे चलामः। न? तर्हि कः कुत्र अस्ति? यथा माता गृहं गृहे, माता गृहे अस्ति। न? पुष्पम लता। दीपाली महोदय। पुष्पं लते अस्ति। लता इत्यस्य किं भविष्यति? ऋषिराज। पुष्पं लते अस्ति। लतेन लता लतायाम किं भविष्यति ऋषिराज जी? पुष्पं लतायाम् अस्ति। शोभनम्। अधुना सम्यक्। लता लतायाम्। ज्ञानं पुस्तकम्। गीता सोलंकी महोदय। ज्ञानं पुस्तके अस्ति। शोभनम्। ज्ञानं पुस्तके अस्ति। शिक्षा जैन जी। फलं वृक्षः। फलं वृक्षे अस्ति। आम्, सम्यक्। मदन काप्रे महोदय। छात्रः विद्यालयः। छात्रः विद्यालये अस्ति। छात्रः विद्यालये अस्ति। शोभनम्। शालिनी महोदय। चालकः याने अस्ति। चालकः याने। यानयाम् अस्ति। यानं याने। केवलम् आकारान्त नाम स्त्रीलिङ्गे भवति। लता लतायां, घटी घट्याम्। अत्र तु नपुंसकलिङ्ग आसीत्, अतः यानं याने, फलं फले, पुस्तकं पुस्तके, सङ्गणकं सङ्गणके, द्वारं द्वारे, न? गृहं गृहे। वैद्यः आसन्दः। तर्हि उर्वशी महोदय। वैद्यः आसन्दे अस्ति। वैद्यः आसन्दे अस्ति। विनीता पारस महोदय। चित्रं पाठः। विनीता महोदय। अस्तु। आं महोदय। वाक्यं चित्रं पाठः। चित्रं पाठे अस्ति। चित्रं पाठे अस्ति। सम्यक्। अब इदानीं चित्रं दृष्ट्वा भवन्तः वाक्यानि वदन्तु। न? अत्र अस्ति यत्र उच्यते पनसं, न? पनसम् अथवा पनसफलं किमपि वक्तुं शक्नुवन्ति। तर्हि कः वदिष्यति? हस्तम् उत्थापयेत्। गीता महोदय। आं महोदय। पनसं वृक्षे अस्ति। पनसं वृक्षे अस्ति अथवा पनसं पनसानि, न? पनसं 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 पनसानि वृक्षे सन्ति। सम्यक्। शोभनम्। अग्रे वदिष्यति धापू चौधरी जी। प्रथमं वाक्यं दृष्ट्वा वदतु। लेखनी हस्ते अस्ति। लेखनी हस्ते अस्ति। शोभनम्। अग्रिमं वाक्यं वदिष्यति गायत्री गणेश राव महोदय। गायत्री महोदय। व्यजनं। न, अत्र अस्ति शुनकः, कटः अथवा उत्पीठिका, तल्पः, किमपि वक्तुं शक्नोति। शुनकः अस्ति, कटः अस्ति। शुनकः कटे अस्ति। आम्, शुनकः कटे अस्ति। शोभनम्। अथवा उत्पीठिका अस्ति चेत् किं भविष्यति? शुनकः उत्पीठिकाभ्याम् अस्ति। उत्पीठिकायाम्। उत्पीठिका उत्पीठिकायाम्। सम्यक्। शोभनम्। बहुत्तमम्। प्रीति महोदय। नक्षत्रम् आकाशः। नक्षत्रम् आकाशः। शिक्षा नायक जी।
नक्षत्रम अथवा नक्षत्राणि कुत्र सन्ति? नक्षत्राणि आकाशे सन्ति। सम्यक्, शोभनम्। अग्रे उपासना सिधु जी। चित्रं दृष्ट किम्? मीन समुद्रे अस्ति। मीनः समुद्रे अस्ति। अस्तु, समुद्रे अस्ति अथवा जले, जलं जले, मीनः समुद्रे अस्ति। एतदपि वाक्यं समीचीनं, समुद्रे अपि। अस्तु, अग्रे वदिष्यति किं नाम? ऋषिराज। आम महोदय। पुस्तकं पुस्तकालयः। पुस्तकं पुस्तकालये अस्ति। हाँ, शोभनं, बहुत्तमं, सम्यक्, उत्तमः बालकः। वानरः शाखा। अग्रे वदिष्यति राधे राधे बालाजी। वानरः शाखा। वानरः शाखायाम् आम, शोभनं, शाखा शाखायाम्। अग्रे धापुजी वदतु। शीघ्रं शीघ्रं, भवन्तः वाक्यानि न वदन्ति। वाक्यं न वदिष्यन्ति चेत् भाषा न आगमिष्यति, न तु विकासः। तदर्थं सम्यक् वा वदन्तु। शिक्षानायकजी वदतु वाक्यं। न मार्गे अस्ति। किं मार्गे अस्ति? न मार्गे अस्ति। भवत्या अर्धध्वनिः एव आगच्छति। यानम् अथवा लोकयानं, बसयानं लोकयानं मार्गे अस्ति। शिक्षा जैन जी। अहं नायिका अस्मि। अस्तु, नायिका भवेत्, यत्किमपि भवेत् वदतु। पशु का नाम क्या होगा? किम् अत्र अस्ति? बिडालः, बिल्ली अस्ति, बिडालः। बिडालः स्यूते। स्यूतः नास्ति, अत्र अस्ति उपाहनं। जूता अस्ति, जूता, शू, उपाहनं। बिडालः उपाहनं। बिडालः कुत्र अस्ति? बिडालः उपाहने अस्ति। आम्, बिडालः उपाहने अस्ति। मूर्तिः अथवा गणेशः पेटिकायाम्। अहं तु उत्तरमेव उक्तवान्। अस्तु, गणेशः पेटिकायाम् अस्ति अथवा मूर्तिः पेटिकायाम् अस्ति। चलतु, अद्य अभ्यासं कुर्मः अग्रे। अद्य मङ्गलवासरः, श्वः बुधवासरः, परश्वः गुरुवासरः, प्रापरश्वः शुक्रवासरः, ह्यः सोमवासरः, पर्ह्यः रविवासरः, प्रापर्ह्यः शनिवासरः। अब अधुना चिन्तयन्तु, अद्य कः वासरः अस्ति? अद्य गुरुवासरः। तर्हि तदनुगुणमपि पश्यन्तु। अद्य गुरुवासरः, श्वः शुक्रवासरः, परश्वः शनिवासरः, प्रापरश्वः रविवासरः। अद्य गुरुवासरः, ह्यः बुधवासरः, पर्ह्यः मङ्गलवासरः, प्रापर्ह्यः सोमवासरः। तर्हि एवं प्रकारेण अभवत्। अधुना भवन्तः यः वक्तुमिच्छति हस्तम् उत्थापयेत्। शिक्षा जैन जी वदतु। अद्य गुरुवासरः, शुक्रवासरः, परश्वः शनिवासरः, प्रपरश्वः रविवासरः। अद्य गुरुवासरः, ह्यः बुधवासरः, पर्ह्यः मंगलवासरः, प्रपर्ह्यः सोमवासरः। सम्यक्, उत्तमं, शोभनं। गीता सोलंकी महोदय। हाँ महोदय। अद्य गुरुवासरः, श्वः शुक्रवासरः, परश्वः शनिवासरः, प्रपरश्वः रविवासरः।
अद्य गुरुवासरः यः बुधवासरः परयः मङ्गलवासरः प्रपरयः सोमवासरः तर्हि अद्य चिन्तयन्तु अद्य अस्ति रविवासरः तर्हि कः वदिष्यति अद्य रविवासरः न यः न उक्तवान् पूर्वं सः वदेत् अनन्तरं भवती तु वक्तुमेव शक्नोति उपासना जी वदतु यावत् अहं नाम न स्वीकरोमि कोऽपि वक्तुमेव न इच्छति न पश्यतु शिक्षा जी अथवा गीता जी किमर्थं वदति एकवारं वदिष्यति उत्साहः आगच्छति न तदर्थं शुद्धम् अस्ति अथवा अशुद्धम् अस्ति एवं तु अहं न वदामि यत् अशुद्धं मा वदन्तु न तर्हि शुद्धं भवेत् अथवा अशुद्धं भवेत् प्रयासं करिष्यन्ति तदा एव भाषायां शुद्धिः भविष्यति न वदन्तु स्वयमेव हस्तम् उत्थापयन्तु मम तत्र कस्यापि नामोच्चारणस्य समयः न भवेत् भवन्तः यदि हस्तम् उत्थापयिष्यन्ति स्वयमेव चेत् अहं तदेव नाम स्वीकरिष्यामि अस्तु वदतु उपासना जी अगः गुरुवासरः सवः शुक्रवासरः परस्वः शनिवासरः परप्रस्वः रविवासरः आहः बुधवासरः ह्यः परह्यः अस्तु महोदय प्रप्राह सोमवासरः प्रापर्ह्यः सोमवासरः तर्हि एकवारम् अत्र उच्चारणं कुर्वन्तु केवलम् अद्य श्वः परश्वः प्रापरश्वः अद्य ह्यः पर्ह्यः प्रापर्ह्यः अस्तु अधुना वदिष्यति अर्जुन पंडित जी अद्य गुरुवासरः नास्ति अहं वदन् अस्मि न अद्य अस्ति रविवासरः अद्य रविवासरः अद्य रविवासरः स्वः सोमवासरः परश्वः मंगलवासरः प्रपस्वः बुधवासरः ह्यः शनिवासरः परह्यः शुक्रवासरः प्रपरयः गुरुवासरः सम्यक् उत्तमम् चलतु अन्यः कोऽपि न वदिष्यति चेत् अहम् अग्रे चलामि इदानीं गणेशस्य दिनचर्या गणेशः कदा किं करोति तस्मिन् विषये वयं जानीमः गणेशः 5 वादने जागरणं करोति गणेशः कदा जागरणं करोति यः वक्तुमिच्छति अग्रे हस्तम् उत्थापयेत् अन्यथा अत्र कस्यापि ध्वनिः सम्यक् न आगच्छति गीता सोलंकी महोदय गणेशः सपाद 5 वादने दन्तधावनं करोति गणेशः कदा दन्तधावनं करोति गणेशः सपाद 5 वादने दन्तधावनं करोति आम् शिक्षा जैन जी गणेशः कदा योगासनं करोति गणेशः 5:30 वादने योगासनं करोति सम्यक् विवेक प्रजापति जी गणेशः कदा स्नानं करोति गणेशः 7:30 वादने स्नानं करोति सम्यक् ऋषिराज जी गणेशः कदा पूजां करोति गणेशः 7 वादने पूजां करोति सम्यक् शोभनम् अग्रे वदिष्यति यशा वर्मा महोदय गणेशः कदा अल्पाहारं करोति यशा वर्मा जी तु वदति एव न वाक्यं न वदिष्यति चेत् अत्र लाभः नास्ति अतः मुखम् उद्घाटयन्तु विवेक प्रजापति जी गणेशः 8:30 वादने
अल्पाहारं करोति। शोभनं। पादोन अष्टवादने। सुन्दरं, सम्यक्। अग्रे अस्ति गणेशः कदा अध्ययनं करोति वदिष्यति सिकंदर सती महोदय। अस्तु, न वदिष्यति सिकंदर जी। प्रीति जायसवाल महोदय, गणेशः कदा अध्ययनं करोति? गणेशः 9 वादने अध्ययनं करोति। ध्यानेन पश्यतु किं लिखितमस्ति। 8 वादने अस्ति। चष्मा अस्तु, 8 वादने अध्ययनं करोति। सम्यक्। राधे राधे बालाजी, गणेशः कदा विद्यालयं गच्छति? गणेशः गणेशः पादोनदशवादनम्। गणेशः पादोनदशवादनं पाद ऊनदशवादनं विद्यालयं गच्छति। तर्हि अत्र भविष्यति पादोनदशवादने विद्यालयं गच्छति न? अस्तु। पादोनदशवादने। उपासना जी, गणेशः कदा गृहम् आगच्छति? गणेशः 4:15 गृहम् आगच्छति। सम्यक्, शोभनम्। अग्रे वदिष्यति दीपाली महोदय। गणेशः कदा क्रीडाङ्गणं क्रीडति? अस्तु, शिक्षा जैन जी। गणेशः सपाद 5 वादने क्रीडाङ्गणं क्रीडति। गीता सोलंकी महोदय। गणेशः पादोन 9 वादने दूरदर्शनं पश्यति। उपासना सिद्धू जी। गणेशः 10 वादने निद्रां करोति। निद्रां करोति। ऋषिराज जी। आम् महोदय। वदतु, किमपि वाक्यं वदतु। गणेशः 10 वादने निद्रां करोति। शोभनम्, उत्तमम्। पश्यतु, बालकाः वदति, भवन्तः एव न वदन्ति न? अग्रे संख्यां पठामः। संख्यां न, शून्यम्। पृच्छतु। महोदय, क्रीडांगण आया था जहाँ पर, तो वहाँ क्रीडांगणे हो सकता है क्या? हाँ, क्रीडाङ्गणे भवितुं शक्नोति। मूलरूपेण तु अत्र क्रीडाङ्गणे एव न, क्रीडाङ्गणे क्रीडति न, अत्र क्रीडाङ्गणं गच्छति भवेत् तदा समीचीनम्। अत्र वाक्यमासीत् अतः अहम् उक्तवान्। अत्र सम्यक् वाक्यं तु तदेव भविष्यति। यतोहि क्रीडनं भवति तर्हि कुत्र क्रीडति न, क्रीडाङ्गणे क्रीडति। उत्तमः प्रश्नः भवत्याः। शून्यम् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश विंशतिः बहवः जनात्र उच्चारणं कुर्वन्ति विंशतिः। हरि ओम्। बहवः जनात्र विंशतिः इति कुर्वन्ति, विंशतिः न, विंशतिः। 30 चत्वारिंशत्
पंचाशत् पंचाशत् षष्टिः षष्टिः सप्ततिः सप्ततिः अशीतिः अशीतिः नवतिः नवतिः शतम्। अदर ऋषिराज जी, भगवान इससे पहले के जो 2 वीडियो हैं यूट्यूब पर, आप उससे देख करके बाकी का जो बचा 2 दिन का है उसको देख लीजिए ना। हाँ महोदय। 2 दिन नहीं आए थे जो, उसका अभ्यास करिए। पीडीएफ एक समूहे अहं प्रेषितवानासं तेन माध्यमेन अभ्यासं करोतु। अग्रे किंचित् यदवस् इतोपि समयविषये पठिष्यामः। हाँ, कः समयः? पंचवादनं कः समयः? पंचवादनं समयः षड्वादनं। पंचवादनतः अग्रे चलामः। षड्वादनं कः समयः? षड्वादनं अत्र कः समयः? एकादशवादनम्। एकादशवादनं सपाद पंचवादनं कः समयः? सार्धचतुर्वादनं। यथा अत्र अस्ति सार्धचतुर्वादनम्, अत्र अस्ति सार्धपञ्चवादनं। कः समयः? सार्धपञ्चवादनं। पादोन अष्टवादनं कः समयः? अभिधानीम् एकः एकः कोऽपि वदेत् न। तर्हि शिक्षा जैन जी भवती आरम्भं करोतु। षड्वादनं 4 अपि वाक्यानि वक्तव्यानि सन्ति। आम् आम् महोदय। षड्वादनं सपादषड्वादनं षड्वादनं पादोनषड्वादनं। अन्यः कः वक्तुम् इच्छति? गीता महोदय। सप्तवादनं सपाद सप्तवादनं सार्ध सप्तवादनं पादोन अष्टवादनं। उपासना जी। अष्टवादनं सपादष्टवादनं सार्धष्टवादनं पदोन नववादनं। पादोन नववादनं। सम्यक्। ऋषिराज जी। हाँ महोदय। 9 सपाद नववादनम्। 9 अत्र किमपि नास्ति न। कः समयः अत्र अस्ति, अतः नववादनं। वादने इति न भविष्यति, वादनम्। आं महोदय। 9 सपाद 9 शोभनम्। सार्ध 9 पादून 10 पश्यन्तु, अयं बालकः भवताम् अपेक्षया सम्यक् वदति। भवन्तः पठन्ति एव न। अस्तु, अर्जुन पंडित जी वदिष्यति अग्रिमं वाक्यम्। 10 वादनं सपाद 10 वादनं सार्ध 10 वादनं पादोन एकादश वादनम्। अन्तिमरूपेण प्रीति जायसवाल महोदय हस्तम् उत्थापितवान् अस्ति, उत्थापितवती अस्ति। अतः 12 भवत्याः अस्ति। 12वादनं सपाद 12वादनं सार्ध 12वादनं पादोन एकं वादनं। पादोन एकवादनं। सम्यक्, उत्तमम्। तर्हि वयं शान्तिमन्त्रम् उक्त्वा विरमामः। यदि अन्यस्य कस्यापि प्रश्नः अस्ति चेत् अनन्तरं पृच्छन्तु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः। शान्तिमन्त्रं यदा भवति तदा धन्यवादः गुरुजी। नमो नमः। नमो नमः। गुरुजी एक प्रश्न था जी।
जो शांति बोला है उसमें लास्ट में जो था वो लिखा कुछ था, बोल कुछ रहे थे। हाँ, तत्र किमस्ति आपनुयात मतलब भी प्राप्त हो, माँ कश्चित दुःखमाप्नुयात, किसी को भी दुख प्राप्त नहीं हो। हाँ, भवेत होना चाहिए ना, नहीं प्राप्त होना चाहिए, दोनों एक ही है, बस थोड़ा सा पाठ भेद है। नहीं, अच्छा है ना, नया सीखने को मिलेगा। अस्तु तर्हि वयं श्वः मिलामः समयेन, आगच्छामः, नमो नमः।